दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितं अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं
नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं
विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं
नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं
विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं
नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् दुष्टारिष्टविनाशाय पराय परमात्मने लम्बोदरं महावीर्यं नागाय यज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं विघ्नव्यूहविनाशनम् लम्बोदरं महावीर्यं नागयज्ञोपशोभितम् अर्धचन्द्रधरं देवं